अथ श्रीस्कन्दपुराणोक्तं रुद्रकवचम् विनियोगः। ॐ अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य दूर्वासऋषिः अनुष्टुप्छन्दः। त्र्यम्बकरुद्रो देवता ह्रां बीजं श्रीं शक्तिः ह्रीं कीलकं मम मनसोऽभीष्टसिद्ध्यर्थे जपे पाठे च विनियोगः। ध्यानम्। शान्तं पद्मासनस्थं शशिधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूरं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तम् नागं पाशं च घण्टां प्रलयहुतवहम् साङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि पार्वतीशं नमामि। दूर्वास उवाच प्रणम्य शिरसा देवं स्वयंभुपरमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुम् रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा रुद्रौ मे जाग्रतः पातु पातु पार्श्वौ हरस्तथा शिरो मे ईश्वरः पातु ललाटन्नीललोहितः नेत्रयोस्त्रम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शम्भुः नासिकायां सदाशिवः वागीशः पातु मे जिह्वाम् ओष्ठौ पात्वम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवाम् बाहौ चैव पिनाकधे हृदयं मे महादेवः ईश्वरो व्यात्सनान्तरम् नाभिं कटिं च वक्षश्च पातु सर्वं उमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदाशिवः स्वयं रक्षतु मेश्वरो गात्राणि च यथाक्रमम् वज्रं च शक्तिदं चैव पाशाङ्कुशधरं तथा गण्डशूलधरान् रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पातु माम् शीतोष्णादथ कालेषु तुहिनद्रुमकण्टके निर्मनुष्ये समे मार्गे
पाहि मां वृषभध्वज इत्येतद्रुद्रकवचं पवित्रं पापनाशनं महादेवप्रसादेन दूर्वासमुनिकल्पितं ममाख्यातं समासेन न भयं तेन विद्यते प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनम् विद्यार्थी लभते विद्यां धनार्थी लभते धनम् कन्यार्थी लभते कन्यां न भयं विन्दते क्वचित् अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात् त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरन्तक पाशं खट्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवेश त्राहि मां जगदीश्वर शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमने गमने चैव त्राहि मां भक्तवत्सल त्वं चित्त्वमादितश्चैव त्वं बुद्धिस्त्वं परायणम् कर्मणा मनसा चैव त्वं बुद्धिश्च यथा सदा सर्वज्वरभयं छिन्धि सर्वशत्रून्निवक्त्यया सर्वव्याधिनिवारणं रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्यो नमः शान्तं पद्मासनस्थं शशिधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूरं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तम् नागं पाशं च घण्टां प्रलयहुतवहम् साङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि पार्वतीशं नमामि दूर्वास उवाच प्रणम्य शिरसा देवं स्वयं भूपरमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुम् रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा रुद्रौ मे जाग्रतः पातु पातु पार्श्वौ हरस्तथा शिरो मे ईश्वरः पातु ललाटन्नीललोहितः नेत्रयोस्त्रम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शम्भुः नासिकायां सदाशिवः वागीशः पातु मे जिह्वां
ओष्ठौ पात्वम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवाम् बाहौ चैव पिनाकधे हृदयं मे महादेवः ईश्वरो व्यात्सनान्तरम् नाभिं कटिं च वक्षश्च पातु सर्वम् उमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदाशिवः स्वयं रक्षतु मेश्वरो गात्राणि च यथाक्रमम् वज्रं च शक्तिदं चैव पाशाङ्कुशधरं तथा गण्डशूलधरान् रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पातु माम् शीतोष्णादथकालेषु तुहिनद्रुमकण्टके निर्मनुष्ये समे मार्गे पाहि मां वृषभध्वज इत्येतद्रुद्रकवचं पवित्रं पापनाशनं महादेवप्रसादेन दूर्वासमुनिकल्पितम् ममाख्यातं समासेन न भयं तेन विद्यते प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनम् विद्यार्थी लभते विद्यां धनार्थी लभते धनम् कन्यार्थी लभते कन्यां न भयं विन्दते क्वचित् अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात् त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरन्तक पाशं खट्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवेश त्राहि मां जगदीश्वर शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमने गमने चैव त्राहि मां भक्तवत्सल त्वं चित्त्वमादितश्चैव त्वं बुद्धिस्त्वं परायणम् कर्मणा मनसा चैव त्वं बुद्धिश्च यथा सदा सर्वज्वरभयं छिन्धि सर्वशत्रून्निवक्त्यया सर्वव्याधिनिवारणं रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्यो नमः। इति श्रीस्कन्दपुराणे दूर्वासप्रोक्तम् रुद्रकवचं सम्पूर्णम्।